सुप्रभातम मित्राणी समस्त को आज शुभ सकाळ आसतु आज आम एसएसबी परीक्षा निमित्त केतोटी प्रश्नपत्र आलोचना करवा साहित्य विषय आपण मैंने जानी एसएसबी वर्तमान 17 तारीख एग्जाम अच्छी केमिति प्रस्तुत होती निश्चित मतामत कर लिखे आसतु डेरी न करी केतोटी प्रश्न आम मंदसार क्रिएटिविटी यूट्यूब चैनल को सब्सक्राइब करना सब्सक्राइब कर दिंतु और पाखरे थी बेल आइकन को दबाई दिंतु जहाँफल नुआ नुआ भिड गुड़िक सर्वप्रथम पाइपर। प्रथम प्रश्न देखा संस्कृत साहित्य आदि काव्यमस्ति संस्कृत साहित्य आदि काव्य कौन अस्ति प्रश्न उत्तर भविष्य 1 नंबर ए रामायणम। आर्षकाव्यमस्ति आर्षकाव्यम महाभारतम। आर्षकाव्येषु 24 सहस्री अस्ति देक्स रामायणम इति 24 सहस्री संहिता इति उच्यते। शतसहस्री कस्याभिधानमस्ति महाभारतस्य। कवेः सादृशं केन क्रियते कवेः सादृशं प्रजापतिना क्रियते। महाभारते कति पर्वाणि सन्ति सर्वे जानन्ति एव 18 पर्वाणि सन्ति। महाभारत युद्धं कति दिनानि यावत् प्रचलत् महाभारत युद्ध 18 दिनानि प्रचलत्। श्रीमद्भगवद्गीता महाभारतस्य कस्मिन् पर्वाणि विद्यते सठिक उत्तरं भविष्यति भीष्म पर्वाणि। जयाख्यं काव्यम् अस्ति महाभारतम्। महाभारतस्य प्रणेता कः कृष्णद्वैपायन। रामायणे कति काण्डानि सन्ति रामायणे 7 काण्डानि सन्ति। पुनः पश्यामः 12 नंबर प्रश्न रामायणे कति सर्गाः विद्यन्ते रामायणे 500 सर्गाणि विद्यन्ते। रामायणस्य प्रणेता कः रामायणस्य प्रणेता वाल्मीकि। बृहत्तन्त्र्या परिगण्यते शिशुपालवधम्। बृहत्तन्त्र्या नास्ति रघुवंशं बृहत्तन्त्र्या नास्ति। लघुतन्त्र्या परिगण्यते रघुवंशम्। लघुत्रया नास्ति किरातार्जुनीयं लघुत्रया नास्ति। रघुवंशे कति सर्गाः सन्ति रघुवंशे 29 सर्गाः सन्ति। दिलीपस्य गोसेवा रघुवंशस्य कस्मिन् सर्गे वर्णितमस्ति द्वितीय सर्गे वर्णितमस्ति। अजविलाप रघुवंशस्य कस्मिन् सर्गे समुपलभ्यते सठिक उत्तरं भविष्यति 8मे सर्गे। रघुवंशस्य 13 सर्गे का कथा वर्णिता अस्ति रामस्य अयोध्या प्रत्यागमनं विषये वर्णितमस्ति। रघुवंशे समुपवर्णित अंतिमराया अस्ति अग्निवर्णः। 23 नंबर प्रश्न आलोचयामः। रघुवंशस्य मंगलाचरणे कस्य वंदना समुपलभ्यते शिवस्य वंदना समुपलभ्यते। कामधेनु शापित अस्ति दिलीपः। नंदिनी कस्या पुत्री अस्ति नंदिनी कामधेनुः पुत्री अस्ति। पुष्कृतावर्तनी पार्थिवेन प्रत्युद्गता पार्थिवत्याः। तदन्तरे सा वीरराजधेनुः दीनख्यमाध्यगतेव सन्ध्या। अत्र उत्तरमस्ति रघुवंशात्। रघुवंशरो प्रसिद्ध पद्यमिदं कस्मात् ग्रन्थात् उद्धृत रघुवंशात्। संचारिणी दीपशिखेव रात्रौ जम जम व्यतिजाय पतिवरा सा नरेन्द्रमार्गात् इव प्रपेदे प्रलीनभावं स भूमिपालः। अनेन श्लोकेन सम्बन्ध कवि विशेषकः अत्र कालिदासः। वर्तन्तो शिष्यकः कौस्तुभः। रघुवंशे कति राज्ञा वर्णनं दरीदृश्यते रघुवंशे 29
राजानां वर्णनं दृश्यते। मेघदूतस्य उपजीव्यकाव्यमस्ति ब्रह्मवैवर्तपुराणं। मेघदूतस्य अभिशप्तः यक्षः कुत्र निवसति? रामगिरौ। मेघदूते यक्षाणां वसतिः कुत्र अस्ति? अलकायाम्। तेत्रिशतमः प्रश्नः आलोचयामः। मेघदूते कैलासपर्यन्तं मेघस्य सहयात्रिणः सन्ति राजहंसः। मेघदूते जहन्नुकन्या का अस्ति? गङ्गा। मेघदूतस्य यक्षः कस्यानुचरः आसीत्? कुबेरस्य। कण्ठाश्लेषप्रणयिनी जने किं पुनरधिरसंस्थे पद्यस्मिन् जनः शब्दः कस्य बोधकः अस्ति? यक्षस्य। कालिदासमते मेघे कति द्रव्याणि विद्यन्ते? मेघे 4 द्रव्याणि वर्तन्ते। कालिदासमते मेघे द्रव्यमिदं नास्त्यैव, आकाश इति द्रव्यं नास्त्यैव। मेघदूते चेतना चेतनेषु प्रकृतिकृपणः कः? कामार्तः। याचां मेघावरमधिगुणे नाधमे लब्धकामा इत्यत्र अधिगुणशब्देन कस्य बोधं भवति? मेघस्य। रिक्तः सर्वो भवति हि लघु पूर्णता गौरवायः सूक्तिरियं कुतः समुद्धृता अस्ति? मेघदूतात्। उद्दामनि प्रथयति शिलाभीष्मभिर्यौवनानि इत्यस्य सम्बन्धः पर्वतविशेषकः नीचै। स्त्रीणां मध्यं प्रणयवचनं विभ्रमो हि प्रियेषु इति स्मृतिसम्बन्धा नदी का अस्ति? निर्बन्ध्या नदी। तर्हि सर्वे जानन्ति SSB आगमिष्यति 17 दिनाङ्के। तर्हि सर्वेषां कृते अभिनन्दनं स्वागतानि। सर्वेषां मङ्गलं भवतु। अस्तु विरमामः। पुनः मिलामः। अन्य एक अध्यायं विषये चर्चा कुर्मः। धन्यवादः। नमो नमः।